ॐ ओंकारबिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनां कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरु ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदं मंत्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंदारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगिनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपतिः परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् ऋषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाधिनाथम्। अथ श्रीमद्भागवत महापुराणं षष्ठस्कन्ध प्रथमोऽध्यायः। श्रीगणेशाय नमः। ॐ नमो भगवते वासुदेवाय। अजामिल उपाख्यान आरंभ। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। निगमकल्पतरोर्गलितं फलं सुखमुखातमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। राजोवाच निवृत्तिमार्गः कथितः आदौ भगवता यथा क्रमयोगोपलब्धेन ब्रह्मणा ददसंश्रुतिः। प्रवृत्तिलक्षणश्चैव त्रैगुण्यविषयो मुने जोषाबलिन प्रकृतेर्गुणसर्गः पुनः पुनः। अधर्मलक्षणा नाना नरकाश्चानुवर्णिता मन्वन्तरश्च व्याख्यात आद्यः स्वयंभुवो जतः। प्रियव्रतोत्थानपदोर्वंशस्तच्चरितानि च द्वीपवर्षसमुद्राणि नद्युद्यानवनस्पते। धरामण्डलसंस्थानं भागलक्षणमानत ज्योतिषां विवराणां च यथेदमसृजत् विभुः। अधुनेह महाभाग यथैवानरकान्नर नानोग्रजातनोन्मात्तान्मे व्याख्यातुमर्हसि। श्रीशुकवाच न चेदिहैवापचितिं जतां हंसः कृतस्य कुर्यान्मन् उक्तिपाणिभिः। ध्रुवं स वै प्रेत्य नरकानुपैति ये कीर्तिता मे भवतस्त्विकजातनाः। तस्मात् पुरैर्वास्वीय पापनिष्कृतै जतेत मृत्युर्विपदत्तात्मना दोषस्य दृष्ट्वा गुरुलाघवं यथा भिषक्चिकित्सेन रुझां निदानवेत्।
राजोवाच दृष्टश्रुताभ्यां तत्पापं जान्नपात्मनोहितं करोति भूयो विवशः प्रायश्चित्तम् अथो कथम् क्वचित् निवर्तते भद्रात् क्वचित् चरति तत्पुनः प्रायश्चित्तं मतो पार्थं मन्ये कुञ्जरशौचवत्। श्रीशुक उवाच कर्मणा कर्मनिर्हारा न ह्यात्यान्ति कहिष्यते अविद्वन्द्वधिकारित्वात् प्रायश्चित्तं विमर्शनम् नाश्नतः पथ्यमेवान्नं व्याधयो अभिभवन्ति हि एवं नियमकृत् राजन् शनैः क्षेमाय कल्पते तपसा ब्रह्मचर्येण शमेन च दमेन च त्यागेन सत्यशौचाभ्यां जमेन नियमेन च देवा वाग्बुद्धियुजिं धारधीरा धर्मज्ञः श्रद्धयान्विता क्षिपन्त्यघं महदपि वेणुगुल्ममिवानलः केचित् केवलया भक्त्या वासुदेवपरायणा अघं धुन्वन्ति कात्स्येन निहारम् इव भास्करः न तथा ह्यघवान् राजन् पूयेत तपादिभिः यथा कृष्णार्पितप्राण तत्पुरुष निसेवया सदृचीनो ह्ययं लोके पन्थः क्षेमो कुतो भयः सुशीला साधवो यत्र नारायणपरायणाः प्रायश्चित्तानि चीर्णानि नारायणपराङ्मुखं न निष्पुन्नन्ति राजेन्द्र सुराकुम्भम् इवापगः सकृत्मन्नः कृष्णपदारविन्दयोर्निवेशितं तद्गुणरागिजैरिह न ते जमं पाशभृतस्य तद्भटान् स्वप्नेऽपि पश्यन्ति हि चीर्णनिष्कृताः अत्र चोदाहरन्तीम् इतिहासं पुरातनं दूतानां विष्णुजमयोः संवादस्तं निबोध मे कन्यकुब्जे द्विजः कश्चित् दासीपतिरजामिळ नाम्ना नष्टसदाचारो दास्याः संसर्गदूषितः वञ्जक्ष्यकैतवैश्चोर्यं गर्हितां वृत्तिमास्थितः बिभ्रत् कुटुम्बम् अशुचिर्जातयामास देहिनः एवं निवस्ततस्तस्य लाळयानस्य सत्सुतान् कालोत्यगान् महान् राजन् अष्टाशीत्यायुषः समाः तस्य प्रभयस्य पुत्रा दश तेषां तुजोभमः बालो नारायणो नाम्ना पित्रोश्च दयितो भृशम् सबद्धहृदयस्तस्मिन् नवर्के कलाभासिनी निरीक्ष्यमाणस्तल्लीलां मुमुदे जरोठो भृशम् भुञ्जानः प्रपिबन् खादन् बालकस्नेहसंसित भोजयन् पाययन् मूढो न वेदागतमन्तकम् स एवं वर्तमानोऽज्ञो मृत्युकाल उपस्थिते मतिं चकारतनये बाले नारायणाह्वये स पाशाहस्तां स्त्रीन् दृष्ट्वा पुरुषान् वृषदारुणान् वक्रतुण्डानूर्ध्वरोम्न आत्मानं नेतुमागतान् दूरे क्रीडनकासक्तं पुत्रं नारायणाह्वयं प्लावितेन सूर्येण उच्चैर्जुहावाकुलेन्द्रियः निशम्य म्रियमाणस्य ब्रुवतो हरिकीर्तनं भर्तृनाम महाराज पार्षदा सहसा पतन् विकर्षतोऽन्तर्हृदयात् दासीपतिं वदामिळं जं प्रेष्यान् विष्णुदूता वारयामासुरोजसा उचुर्निषेधितास्तां स्वे वैवस्वत पुरःसराः केजूयं प्रतिषेद्धारो धर्मराजस्य शासनम् कस्य वा कुतया यातः कस्मादस्य निषेधत किं वा उपदेवा वा जूयं किं सिद्धसत्तमः सर्वे पद्मफलासाख्या पीतकौशेयवासस
किरीटिन कुण्डलिनो लसत्पुष्करमालिनः सर्वे च नूत्नवयसः सर्वे चारुचतुर्भुजा धनुर्निसङ्गासि गदा शङ्खचक्राम्बुजश्रियः दिशो वितिमिरालोका कुर्वन्तः स्वेन रोचसा किमर्थं धर्मपालस्य किङ्करान्नो निषेधतः। श्रीशुक उवाच इत्युक्ते जमदूतैस्तैर्वासुदेवोक्तकारिणः तान् प्रत्युचु प्रहस्येदं मेघनिद्रा दयागिरा विष्णुदूताऊचुः जूयं वै धर्मराजस्य यदि निर्देशकारिण ब्रूत धर्मस्य नस्तत्त्वं यच्च धर्मस्य लक्षणं कथं स्वीत् ध्रियते दण्डः किं वास्य स्थानमीप्सितं दण्डः किं कारिणः सर्वे आहोस्वित् कतिजिन्नूनां जमदूताऊचुः वेदप्रणिहितो धर्मो यधर्मस्तद्विपर्जयः वेदो नारायणः साक्षात् स्वयंभूरिति शुश्रुम येन श्रद्धां नम्यामि बाबा रजः तत्त्वोत्तमो मया गुणानाम् अक्रियारूपैर्विभाव्यन्ते यथा तथम् सूर्योऽग्निः खं मरुद्गावः सोमः सन्ध्याहनिः दिशः कं कुः कालो धर्म इति एते दैहस्य साक्षिणः एतैर्धर्मो विज्ञातः स्थानं दण्डस्य युज्यते सर्वे कर्मानुरोधेन दण्डमर्हन्ति कारिणः सम्भवन्ति हि भद्राणि विपरीतानि च नघा कारिणां गुणसङ्गोऽस्ति देहवान् ह्यकर्मकृत् येन जावान् यथा धर्मो वेह समीहित स एव तत्फलं भुङ्क्ते तथा तावत्तमुत्र वै यथेह देवप्रवरा स्त्रैविध्यम् उपलभ्यते भूतेषु गुणवैचित्र्यात् तत्थान्यं प्रानुमीयते वर्तमानोऽन्यो कालो गुणाभिज्ञापको यथा एवं जन्मान् अन्योरेत धर्माधर्मनिदर्शनम् मनसैव पुरे देवः पूर्वरूपं विपश्यति अनुमीमांसते पूर्वं मनसा भगवानजः यथाज्ञस्तमसा युक्त उपास्ते व्यक्तमेव हि न वेद पूर्वमपरं नष्टजन्म श्रुतिस्तथा पञ्चभिः कुरुते स्वार्थान् पञ्चवेदाथ पञ्चभिः एकस्तु षोडशेन त्रीन् स्वयं सप्तदशश्रुते तदेतत् षोडशकलं लिङ्गं शक्तित्रयं महत् धत्तेनु संस्कृतिं पुंसि हर्षशोकभयार्तिदां देहज्ञोजितसत्षड्वर्गो नेच्छन् कर्माणि कार्यते कोशकार इवात्मानं कर्मणाच्छाद्यमुह्यति न हि कश्चित् क्षणमपि जातु तिष्ठत्यकर्मकृत् कार्यते ह्यवशः कर्म गुणैः स्वाभाविकैर्बलात् लब्ध्वा निमित्तमव्यक्तं व्यक्ताव्यक्तं भवत्युत यथा योनि यथा बीजं स्वभावेन बलीयसा एष प्रकृतिसङ्गेन पुरुषस्य विपर्ययः आसीत् एव न चिरात् सङ्गात् विलीयते अयं हि श्रुतसम्पन्नः शीलवृत्तः गुणालय धृतव्रतो मृदुर्दन्तः सत्यवान् मन्त्रविच्युतिः चार्वज्ञतिथिवृद्धानां शुश्रूषुर्निरहङ्कृतः सर्वभूतसुहृत्साधुर्मितभागनसूयकः एकदासौ वनं जातः पितृसन्दसकृद्विजः आदाय ततोऽवृत्तः फलपुष्पसमित्कुशान् ददर्श कामिनं कञ्चित् शुद्रं सह भुजिष्यया पीत्वा च मधुमैरेयं मदाघूर्णितनेत्रया
मत्तया विश्रथन्निव्या व्यपितं निरपत्रपं क्रीडन्तम् अनुगायन्तम् हसन्तम् अनुयान्तिके दृष्ट्वा तां कामलिप्तेन बाहुना परिरम्भितां जगाम हृदयवशं सहसैव विमोहितः स्तम्भयानात्मनमात्मानं यावत्सत्त्वं यथा श्रुतं न शशाक समाधातुं मनोमदनवेपितं तन्निमित्तस्वरव्राजं ग्रहग्रस्तो विचेतन तामेव मनसा ध्यायन् स्वधर्माद् विररामः तामेव तोषयामास पितृण्यार्थेन यावता ग्रामैर्मनोरमैः कामैः प्रसीदेत यथा तथा विप्रां स्वभार्यामप्रौढां कूले महति लम्बितां विससर्जाचिरात् पाप स्वैरिण्यापाङ्गविद्धति जतस्ततश्च पुण्यनिन्ये न्यायतो धनं बभारास्याः कुटुम्बिन्याः कुटुम्बं मन्दधीरयम् यत् असौ शास्त्रमुल्लङ्घ्य स्वैराचार्यार्यगर्हितः अवर्तत चिरं कालम् अघायुर्शुचिर्मलात् तत एनं दण्डपाणे सकाशं कृतकलिविषं निश्यामो कृतनिर्वेशं यत्र दण्डेन शुध्यति इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे नजामिळोपाख्याने प्रथमोऽध्यायः भीमस्यापि रणे भङ्गो मुनेः अपि मतिभ्रमं यदि शुद्धं अशुद्धं वा मम दोषो न विद्यते श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।